નું રક્ષા કવચ. વિષ્ણુઃ પ્રાચ્યામ સ્થિતશ્ચક્રે વિષ્ણુર્દક્ષિણતો ગદે પ્રતીચ્યામ શારંગધ્રગવિષ્ણુર્વિષ્ણુઃ ખડગે મમોત્તરે ऋषिकेशो विकोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपी हरिर्भूमौ नारसिंहोऽम्बरे मम चूरान्तं मलं चक्रं भ्रमत्येतत् सुदर्शनम् अस्यांशुमाला दुष्प्रेक्ष्या हन्तुं प्रेतनिशाचरान् गदा चेयं सहस्रार्चिरुद्वमन् पावको यथा रक्षो भूतपिशाचानां डाकिनीनां च सातिनी शारङ्गं विस्फुरितं चैव वासुदेवस्य मद्रिपून् तिर्यं मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधाराज्वलज्योतिष्णानिर्धूता ये ममाहिताः ते यान्तु सौम्यतां सद्यो गरुणेनैव पन्नगः ये कूष्माण्डास्तथा यक्षा दैत्या ये च निशाचराः प्रेता विनायकाः क्रूरा मनुष्याजृम्भकाः खगाः सिंहादयो ये पशवो दन्दशूकाश्च पन्नगाः सर्वे भवन्तु मे सौम्या विष्णुचक्रवाहताः चित्रवृत्तिहरा ये च ये जनाः स्मृतिहारकाः बलौजसां च हर्तारश्छाया विध्वंसकाश्च ये चोपभोगहर्तारो ये च लक्षणनाशकाः कूष्माण्डास्ते प्रणश्यन्तु विष्णुचक्रवाहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमेन्द्रियकं तथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तादत् दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमीड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परं जगत्स्वरूपश्च स एव केशवः ऋतेन तेनाच्युतनाम कीर्तनात् प्रणाशमेतु त्रिविधं ममाशुभम् इत्यसावात्मरक्षार्थं कृत्वा वै विष्णुपञ्जरं संस्थितो शावपि वली राक्षसः समुपाद्रवत् ततो द्विजनियुक्तायां रक्षायां रजनीचरः निर्धूतवेगः सहसा तस्थौ मासश्चतुष्टयं यावद्विजस्य देवर्षे समाप्तिर्वै समाधितः जाते जप्यावसानेऽसौ तं ददर्श निशाचरं दीनं हतबलोत्साहं कान्दिशिकं हतौजसं तं दृष्ट्वा कृपयाविष्टः समाश्वास्य निशाचरं पप्रच्छागमने हेतुं सा चाचष्टं यथा तथं स्वभावम् आत्मनो द्रष्टुं रक्षया तेजसः चितिं कथयित्वा च तद्रक्षः कारणं विविधं ततः प्रसीदेत्यब्रवीद विप्रं निर्विण्णः स्वेन कर्मणा बहूनि पापानि मया कृतानि बहवो हताः कृताः स्त्रियो मया बहवयो विधवाः पुत्रवर्जिताः अनागसां च सत्त्वानाम् अल्पकानां क्षयः कृतः तस्मात् पापादहं मोक्षम् इच्छामि त्वत्प्रसादतः पापप्रशमनायालं
पापप्रशमनायालं कुरु मे धर्मदेशनं पापस्यास्य क्षयकरम् उपदेशं प्रयच्छ मे। तस्य तद्वचनं श्रुत्वा राक्षसस्य द्विजोत्तम वचनं प्राह धर्मात्मा हेतुमच्च सुभाषितं। कथं क्रूरस्वभावस्य सतस्तौ निशाचर सहसैव समायाता जिज्ञासा धर्मवर्त्मनि। राक्षसवाच त्वां वै समागतोऽस्मद्ये क्षिप्तोऽहं रक्षया बलात् तव संसर्गतो ब्रह्मन् जातो निर्वेद उत्तमः। का सा रक्षा न तां वेद्मि नास्याः परायणं यस्याः संसर्गमासाद्य निर्वेदं प्रापितं परं। त्वं कृपा कुरु धर्मज्ञ मयि अनुक्रोशमावह यथा पापापनोदो मे भवत्यार्य तथा कुरु। पुलस्तुवाच इत्येवमुक्तः समुनिस्तदा वै तेन रक्षसा प्रत्युवाच महाभागो विमृश्य सुचिरं मुनिः। ऋषिरुवाच यन्मामाहोपदेशार्थं निर्विण्णः स्वेन कर्मणा युक्तमेतद्धि पापानां निवृत्तिरुपकारिका। करिष्ये यातु दानानां न त्वहं धर्मदेशनं तान् सम्पृच्छ द्विजान् सौम्य ये वै प्रवचने रताः। एवमुक्त्वा ययौ विप्रश्चिन्तामाप स राक्षसः कथं पापापनोदः स्याद् इति चिन्ताकुलेन्द्रियः। न चखाद ससत्त्वानि क्षुधा सम्बाधितोऽपि सन् षष्ठे तदा काले जन्तुमेकमभक्षयत् स कदाचित् क्षुधाविष्टः पर्यटन् विपुले वने तदर्शात् फलाहारम् आगतं ब्रह्मचारिणं गृहीतो रक्षसा तेन स तदा मुनिदारकः निराशो जीविते प्राह साम्पूर्वं निशाचरं। ब्राह्मणोवाच भो भद्र ब्रूहि यत्कार्यं गृहीतो येन हेतुना तदनुब्रूहि भद्रं ते अयमस्म्यनुषाधि मां। राक्षसोवाच षष्ठे काले त्वमाहारः क्षुधितस्य समागतः निःश्रीकस्याति पापस्य निर्घृणस्य द्विजद्रुहः। ब्राह्मणोवाच यद्यवश्यं त्वया चाहं भक्षितव्यो निशाचर आयास्यामि तवाद्यैव निवेद्य गुरुवे फलम्। गुर्वर्थमेतदागत्य यत् फलग्रहणं कृतं ममात्र निष्ठा प्राप्तस्य फलानि विनिवेदितुं सत्वं मुहूर्तमात्रं मामत्रैव प्रतिपालय निवेद्य गुर्वे यावद् इहागच्छाम्यहं फलम्। राक्षसोवाच षष्ठे काले न मे ब्रह्मन् कश्चिद् ग्रहणम् आगतः प्रतिमुच्येद देवोऽपि इति मे पापजीविका। एक एवात्र मोक्षस्य तौ हेतुः शृणुस्व तत् मुञ्चाम्यहं संदिग्धं यदि तत् कुरुते भवान्। ब्राह्मणोवाच गुरोर्यन्न विरोधाय यन्न धर्मोपरोधकं तत् करिष्याम्यहं रक्षो यन्न व्रतहरं मम। राक्षस उवाच मया निसर्गतो ब्रह्मन् जातिदोषाद्विशेषतः निर्विवेकेन चित्तेन पापकर्म सदा कृतम् आबाल्यान् मम पापेषु न धर्मेषु रतं मनः तत्
पापसङ्क्षयान्मोक्षं प्राप्नुयां येन तद्वद। यानि पापानि कर्माणि बालत्वाचरितानि च दुष्टां योनिमिमां प्राप्य तन्मुक्तिं कथय द्विज। यद्येतद् द्विजपुत्र त्वं समाख्यास्यस्य शेषतः ततः क्षुधार्तान्मत्तस्त्वं नियतं मोक्षमाप्स्यसि। न चेत् तत् पापशीलो अहमत्यर्थं च्युत्पिपासितः षष्ठे काले नृशंसात्मा भक्षयिष्यामि निघ्रणः। पुलस्त्य एवमुक्तो मुनिसुतस्तेन घोरेण रक्षसा चिन्तामवाप महतीम् अशक्तस्तदुदीरणे। सविमृश्य चिरं विप्रः शरणं जातवेदशं जगाम ज्ञानदानाय संशयं परमं गतः। इति यदि शुश्रूषिते शुश्रूषणादनु व्रतानि वा सुचीर्णानि सप्तार्चिः पातु मां ततः। न मातरं न पितरं गौरवेण यथा गुरुं सर्वदैवावगच्छामि तथा मां पातु पावकः। यथा गुरुं न मनसा कर्मणा वचसापि वा अवजानाम्यहं तेन पातु सत्येन पावकः। इत्येवं मनसा सत्यान् कुर्वतः शपथान् पुनः सप्तार्चिसा समादिष्टा प्रादुरासीत् सरस्वती। सप्रोवाच द्विजसुतं राक्षसग्रहणाकुलं मा भैर्द्विजसुताहं त्वां मोक्षयिष्यामि सङ्कटात्। यदस्य रक्षसः श्रेयो जिह्वाग्रे संस्थिता तौ तत्सर्वं कथयिष्यामि ततो मोक्षं वाप्स्यसि। अदृश्या रक्षसा तेन प्रोक्त्वेत्थं सा सरस्वती अदर्शनं गतासोऽपि द्विजः प्राह निशाचरं। ब्राह्मण उवाच श्रूयतां तौ यच्छ्रेयस्तथान्येषां च पापिनां समस्तपापशुद्ध्यर्थं पुण्योपचयदं च यत्। प्रातरुत्थाय जप्तव्यं मध्याह्ने छयेऽपि वा असंशयं सदा जप्यो जपतां पुष्टिशान्तिदः। ॐ हरिं कृष्णं हृषीकेशं वासुदेवं जनार्दनं प्रणतोऽस्मि जगन्नाथ समे पापं व्यपोहतु। चराचरगुरुं नाथं गोविन्दं शेषशायिनं प्रणतोऽस्मि परं देवं समे पापं व्यपोहतु। शङ्खिनं चक्रिणं शारं धारिणं शक्धरं परं प्रणतोऽस्मि पतिं लक्ष्म्याः समे पापं व्यपोहतु। दामोदरम् उदाराक्षं पुण्डरीकाक्षमच्युतं प्रणतोऽस्मि स्तुतं स्तुत्यैः समे पापं व्यपोहतु। नारायणं नरं शौर्यं माधवं मधुसूदनं प्रणतोऽस्मि धराधारं समे पापं व्यपोहतु। केशवं चन्द्रसूर्याक्षं कंसकेशिनिषूदनं प्रणतोऽस्मि महाबाहुं समे पापं व्यपोहतु। श्रीवत्सवक्षसं श्रीशं श्रीधरं श्रीनिकेतनं प्रणतोऽस्मि श्रियः कान्तं समे पापं व्यपोहतु। यमीशं सर्वभूतानां ध्यायन्ति यतयोऽक्षरं वासुदेवं निर्देश्यं तमस्मि शरणं गतः। समस्तालम्बनेभ्योऽयं व्यावृत्तः
नित्यमनसो गतिं ध्यायन्ति वासुदेवाख्यं तमस्मि शरणं गतः सर्वगं सर्वभूतं च सर्वस्याधारमीश्वरं वासुदेवं परं ब्रह्म तमस्मि शरणं गतः परमात्मानमव्यक्तं यं प्रयान्ति सुमेधसः कर्मक्षयेक्षयं देवं तमस्मि शरणं गतः पुण्यपापविनिर्मुक्ता यं प्रवेश्य पुनर्भवं न योगिनः प्राप्नुवन्ति तमस्मि शरणं गतः ब्रह्मा भूत्वा जगत् सर्वं सदेवासुरमानुषं यः सृजत्यच्युतो देवस्तमस्मि शरणं गतः ब्रह्मद्वेयस्य वक्त्रेभ्यश्चतुर्वेदमयं वपुः प्रभुः पुरातनो जज्ञे तमस्मि शरणं गतः ब्रह्मरूपधरं देवं जगद्योनिं जनार्दनं सृष्टत्वे संस्थितं सृष्टौ प्रणतोऽस्मि सनातनं स्रष्टा भूत्वा स्थिते योगी स्थितावसुरसूदनः तमादिपुरुषं विष्णुं प्रणतोऽस्मि जनार्दनं धृता महीहता दैत्याः परित्रातास्तथासुराः येन तं विष्णुमाद्येशं प्रणतोऽस्मि जनार्दनं यज्ञैर्यजन्ति यं विप्रा यज्ञेशं यज्ञभावनं तं यज्ञपुरुषं विष्णुं प्रणतोऽस्मि सनातनं पातालवीथिभूतानि तथा लोकान् निहन्ति यः तमन्तपुरुषं रुद्रं प्रणतोऽस्मि सनातनं संभक्षयित्वा सकलं यथा सृष्टमिदं जगत् यो वै नृत्यति रुद्रात्मा प्रणतोऽस्मि जनार्दनं सुरासुराः पितृगणाः यक्षगन्धर्वराक्षसाः सम्भूता यस्य देवस्य सर्वगं तं नमाम्यहं समस्तदेवाः सकला मनुष्याणां च जातयः यस्यांशभूता देवस्य सर्वगं तं नतोऽस्म्यहं वृक्षगुल्मादयो यस्य तथा पशुमृगादयः एकांशभूता देवस्य सर्वगं तं नमाम्यहं यस्मान्नान्यत् परं किंचिद् यस्मिन् सर्वं महात्मनि यः सर्वमध्यगोऽनन्तः सर्वं तं नमाम्यहं यथा सर्वेषु भूतेषु गूढोऽग्निरिवदारुषु विष्णुरेवं तथा पापं ममाशेषं प्रणश्यतु यथा विष्णुमयं सर्वं ब्रह्मादिसचराचरं यच्च ज्ञानपरिच्छेद्यं पापं नश्यतु मे तथा शुभाशुभानि कर्माणि रजः सत्त्वतमांसि च अनेकजन्मकर्मोत्थं पापं नश्यतु मे तथा यन्निशायां च यन्मध्याह्नापराह्वयो संज्ञयोश्च कृतं पापं कर्मणां मनसा गिरा यत्तिष्ठता यद्व्रजता यच्च सव्यागतेन मे कृतं यत्शुभं कर्म कायेन मनसा गिरा अज्ञानतो ज्ञानतो वा मदाच्चलितमानसैः तत्क्षिप्रं विलयं यातु वासुदेवस्य कीर्तनात् परदारपरद्रव्ये वाञ्छाद्रोहोद्भवं च यत् परपीडोद्भवां निन्दां कुर्वता यन्महात्मनां यच्च भोज्ये तथा पेये
भक्षे चोष्ये विलेहने तत् यातु विलयं तोये यथा लवणभाजनम्। यद् बाल्ये यच्च कौमारे यत् पापं यौवने मम वयः परिणतौ यच्च जन्मान्तरे कृतं तन्नारायण गोविन्द हरिकृष्णेश कीर्तनात् प्रयातु विलयं तोये यथा लवणभाजनम्। विष्णवे वासुदेवाय हरये केशवाय च जनार्दनाय कृष्णाय नमो भूयो नमो नमः। भविष्यन्नरकघनाय नमः कंसविघातिने अरिष्टकेशिश्चाणूरदेवारिक्षिणे नमः। कोऽन्यो बलेर्वञ्चयिता त्वामृते वै भविष्यति कोऽन्यो नाशयति बलात् दर्पः है भूपतेः। कः करिष्यत्यथान्यो वै सागरे सेतुबन्धनं वधिष्यन्ति दशग्रीवं कः सामात्य पुरः शरं। कस्त्वामृतेऽन्यो नन्दस्य गोकुले रतिमिष्यति प्रलम्बपूतनादीनां त्वामृते मधुसूदन। निहन्ताप्यथवा शास्ता देवदेव भविष्यति जपन्नेवं नरः पुण्यं वैष्णवं धर्ममुत्तमम्। इष्टानिष्टप्रसङ्गेभ्यो ज्ञानतोऽपि वा कृतं तेन तु यत् पापं सप्तजन्मान्तराणि वै महापातकसंज्ञं वा तथा चैवोपपातकं। यज्ञादीनि च पुण्यानि जपहोमव्रतानि च नाशयेद्योगिनां सर्वम् आमपात्रमिवाम्भसि नरः संवत्सरं पूर्णं तिलपात्राणि षोडश। अहन्यहनियो दद्यात् पठत्येच्च तत्समम् अविलुप्तब्रह्मचर्यं सम्प्राप्य स्मरणं हरेः विष्णुलोकं वाप्नोति सत्यमेतन्मयोदितं यथैतत् सत्यमुक्तं मे न ह्यल्पमपि मे मृषा। राक्षसस्त्रस्तसर्वाङ्गं तथा मामे सुमुञ्चतु। पुलस्त्य उवाच एवमुच्चारिते तेन मुक्तो विप्रस्तु राक्षसा अकामेन द्विजो भूयस्तमाह रजनीचरं। ब्राह्मणोवाच एतद् भद्रमया ख्यातं तव पातकनाशनं विष्णोः सारस्वतं स्तोत्रं यज्जगाद सरस्वती हुतासनेन प्रहिता मम जिह्वाग्रसंस्थिता। जगादैनं स्तवं विष्णोः सर्वेषां चोपशान्तिदन्। अनेनैव जगन्नाथं त्वमाराधय केशवं ततः सा पापनोदं तु स्तुते लप्स्यसि केशवे। अहर्निशं हृषीकेशं स्तवेनानेन राक्षस स्तुहि भक्तिं दृढां कृत्वा ततः पापाद् विमुच्यसे। स्तुतो हि सर्वपापानि नाशयिष्यस्ते संशयं स्तुतो हि भक्त्यां नृणां वै सर्वपापहरो हरिः। पुलस्तुवाच ततः प्रणम्य तं
विप्रं प्रसाद्य सा निशाचरः तदैव तपसे श्रीमान् शालिग्राममगाद्वशे अहर्निशं शयैवैनं जपन् सारस्वतं स्तवं देवक्रियारतिर्भूत्वा तपस्तेपे निशाचरः समाराध्य जगन्नाथं सतत्रिपुरुषोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं वाप्तवान् एतत्ते कथितं ब्रह्मन् विष्णोः सारस्वतं स्तवं विप्रवक्त्रस्थया सम्यक् सरस्वत्या समीरितं य एतत् परमं स्तोत्रं वासुदेवस्य मानवः पठिष्यति स सर्वेभ्यः पापेभ्यो मोक्षमाप्स्यति। इस प्रकार श्री वामन पुराण में 85वां अध्याय पूरा हुआ। बोलो वृंदावन बिहारी लाल की जय।